उपसंहारः। सुधाशास्त्रमिदं ह्येवं नवधारासु निर्मितम्। श्वसितिनिष्ठया साक्षात् अक्षरपुरुषोत्तमे। स्वामिवार्तामृतं दिव्यं दिव्यं च वचनामृतं। गुरूणां चरितं दिव्यं गुरुलेखामृतं शुभम्। गुरुलाभामृतं साक्षात् हरये गुरवे तथा। पञ्चामृताभिषिक्तोऽहं सुधाञ्जलिं समर्पये। शब्देषु साधितं यद्धि सप्रपञ्चं निरूपितं। नैके तदद्य जीवन्ति गुरुसत्सङ्गवैभवात्। सन्तुष्टा दृढनिष्ठातो यक्षरपुरुषोत्तमे। सत्सङ्गे बहवो दृष्टाः शास्त्रक्लेशविवर्जिताः। सत्सङ्गान्नाधिकं किञ्चित् गुरुप्रसङ्गदक्षणात्। एतादृग्ग्रन्थकोटिभ्यः सत्सङ्ग उत्तमस्ततः। श्वासे श्वासे च सत्सङ्गं दिव्यमलौकिकं शुभम्। पूरयेति गुरो याचे ग्रन्थान्ते भद्रभावतः। यत्पादरेणौ हरिकृष्णकाङ्क्षा यद्दुःखदाने हरिकृष्णभीतिः। यद्दर्शने च हरिकृष्णवाञ्छा तदक्षरं श्रीप्रमुखं नमामि। सद्धर्मसुज्ञानविरागयुक्त भक्तौ परायां सततं यदात्मा। एकान्तिको वाडववः निसङ्गः सेवा यदीया हरिकृष्णतुल्या। मोक्षस्य द्वारं समपावृतं स्यात् प्रकृष्टसङ्गेन च यात्मबुद्ध्या। साक्षात्कराग्रे परमात्मबोधः प्रीतौ कृतायां प्रमुखे दृढायाम्। नयनकमलमध्ये दर्शको भक्तिपुत्रः। चरणकमलमध्ये व्राजको भक्तिपुत्रः। वदनकमलमध्ये भाषको भक्तिपुत्रः। प्रमुखसकलकार्ये कारको भक्तिपुत्रः। प्रणौमि सहजानन्दं परमं ब्रह्म शाश्वतम्। प्रणमामि गुणातीतम् अक्षरब्रह्मसंज्ञितम्। ब्रह्मपरम्परां वन्दे सम्प्रदायाभिरक्षिणीम्। प्राग्जीभक्तं सदा शान्तं
सिद्धान्तपुरुषं तथा यज्ञपुरुषदासं च यानन्दब्रह्मयोगिनं शास्त्रान्ते मङ्गलात्मानं वन्देऽहं प्रमुखं गुरुम् महन्तस्वामिनं नौमि दयामूर्तिं कृपान्वितं यत्सान्निध्येन मे चित्तं शान्तायते सुखायते। एवं परब्रह्मस्वामिनारायणप्रबोधित ब्रह्मस्वरूपगुणातीतगुरुपरम्परोपबृंहित ब्रह्मविद्यालक्षणाक्षरपुरुषोत्तमदर्शनसङ्ग्राहिकाः स्वामिनारायणसिद्धान्तकारिकाः समाप्ताः।